सक्रियं तपो भद्रपुंसा कोणी सुवर्ण कलसे निखला वसानी। संसार सागर विगंगन हेतु सेतु मालभ्ये त्र्यंबके जिनां जिनेन्द्रम्। ॐ ह्रीं श्रीमन्तं भगवन्तं कृपाशन्तं विश्वादि महावीरप्रयत्नं चतुर्विंशति तीर्थङ्कर आद्यनामे आद्य जम्बूद्वीपे भरतक्षेत्रे आर्यखण्डे भारतदेशे आमादि भारतदेशे सोमपुरा नामे नगरे मिथिलापुरी नामे नगरे उत्तर प्रदेशे मासु उत्तम मासे वीरनगर संवत 2550 मासे उत्तम मासे फाल्गुन मासे कृष्ण पक्षे चतुर्थी तिथे श्री पद प्रभु भगवान के महामोक्ष कल्याणक महोत्सवे पौराणिक समय मुनिलारिका श्रावक साधिका सकल गंशार्थम चतुर्कलशाभिषेकम करोमि स्वाहा।